संस्कृत ईपीजी पाठशालायां भवतां सर्वेषां स्वागतम् अस्ति। अहमस्मि डॉक्टर सुमन कुमार झा। अहं श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य साहित्य विभागे सहायकाचार्यपदे कार्यरतोऽस्मि। अद्य संस्कृत ईपीजी पाठशालायां संस्कृत काव्यशास्त्रान्तर्गतं काव्यदोषाः इति विषयम् अधिकृत्य व्याख्यानं करोमि। तत्रापि व्याख्याने अस्मिन् साहित्यशास्त्रे दोषस्वरूपम् अथ च साहित्यशास्त्रे पददोषानां निरूपणम् इति विषयद्वयम् अत्र सम्मिलितम् अस्ति। इदानीं प्रस्तावना। साहित्यशास्त्रस्य विवेच्यतत्त्वेषु दोषतत्त्वमपि महत्त्वपूर्णम् अस्ति। काव्यम् उत्तमं भवेत् एतदर्थं निर्दोषत्वम् आवश्यकम्। अतएव सर्वैः काव्यशास्त्रकारैः अहमिकया काव्यस्य निर्दोषता स्वस्व साहित्यशास्त्रग्रन्थे प्रतिपादिता। इत्युक्ते काव्येभ्यः निर्दोषता सुतराम आवश्यकी इति साहित्यशास्त्राचार्याणां मतम्। तत्र भरताद आरभ्य पंडितराज जगन्नाथ पर्यन्तं ततः आधुनिक काव्यशास्त्र पर्यन्तं विरचितेषु सर्वेषु साहित्यशास्त्रीय ग्रंथेषु दोष प्रकरणस्य साहित्यशास्त्रकारैः अतिविस्तरेण विवेचनं कृतं। तत्र कारणम् इदमेव विद्यते यत् काव्यं निर्दुष्टं भवेत्, काव्यम् उत्तमं भवेत्। यतो हि दोषाः काव्यस्यापकर्षकाः भवन्ति। यथा च उक्तं विश्वनाथाचार्येण काव्यस्यापकर्षकाः दोषाः। पुनः मम्मटाचार्येणापि उक्तमस्ति मुख्यार्थतिर्दोषः रसश्च मुख्यः। अतः यदि काव्येषु दोषाः भवन्ति चेत् काव्ये काव्यत्वं न जायते इति धिया तत्र दोषानां निवारणं नितराम् एव आवश्यकम् इति आचार्याणां मतम्। तत्र दोषतत्त्वानाम् अभिज्ञानाय साहित्यशास्त्रस्य ज्ञानम् अपेक्षितमस्ति। अतएव सर्वैः आचार्यैः तत्त्वस्यास्य व्याख्यानं स्वस्वग्रन्थेषु कृतम् अस्ति। तत्र काव्यदोषानां विभाजनम् अपि आचार्यैः कृतम् अस्ति। तत्र पञ्चविधाः काव्यदोषाः प्रायशः प्रसिद्धाः सन्ति। यथा पददोषाः, पदांशदोषाः, वाक्यदोषाः, अर्थदोषाः, रसदोषाश्च। पुनः दोषानां वर्गीकरणं नित्यानित्ययोः आधारे अपि कृतम् अस्ति आचार्यैः। तत्र ये नित्यदोषाः भवन्ति ते तु सर्वदा सर्वथा च त्याज्याः इत्यपि आचार्याणाम् अभिमतम् अस्ति। तत्र पाठे अस्मिन् साहित्यशास्त्रकाराणां साहित्यशास्त्राचार्याणां दोषविषयकं चिन्तनम् ऐतिहासिककालक्रमेण अत्र प्रस्तूयते। तेनैव सह पददोषानामपि निरूपणं पाठे अस्मिन् क्रियते इति। आचार्य भरतमते दोषस्वरूपं। साहित्यशास्त्रस्य प्रथमो ग्रन्थो अस्ति नाट्यशास्त्रं। ग्रन्थोऽयं 37 अध्यायेषु विभक्तः। ग्रन्थस्यास्य कर्ता अस्ति भरतमुनिः। भरतमते दोषाः गुणविघातकाः भवन्ति। तेन 10 काव्यदोषाः प्रदर्शिताः। यथा गूढार्थम् अर्थान्तरम् अर्थहीनं भिन्नार्थमेकार्थम् अभिप्लुतार्थं न्यायादपेतं विषमं विसन्धि शब्दच्युतं वै 10 काव्यदोषाः। अर्थात अगूढ़दोषः, अर्थान्तरदोषः, अर्थहीनदोषः, भिन्नार्थदोषः, एकार्थदोषः, अभिप्लुतार्थदोषः, न्यायाद अपितदोषः, विषमदोषः, विसन्धिदोषः, शब्दच्युतदोषश्च
भरतमुनिना दोषस्वरूपं न प्रतिपादितम्। काव्य दोष स्वरूप संदर्भे ध्वनिकारात् पूर्ववर्तीनाम् आचार्याणां परवर्तीनाम् आचार्याणां च मतं भिन्नं वर्तते। तत्र ध्वनिकारात् पूर्ववर्तीभिः भरत भामह दण्डी वामन रुद्रट प्रभृतिभिराचार्यैः दोषस्य सम्बन्धः काव्यगुणैः सह स्थापितः। परं ध्वनिकारात् परवर्तीभिराचार्यैः दोषस्य सम्बन्धो रसेन सह स्थापितः। भरतमुनिः दशदोषान् निरूप्य तत्र उक्तवान् एते दोषास्तु विज्ञेयाः एत एव विपर्यस्ताः गुणाः। भामह मते काव्यदोषाः। भरतानन्तरं भामहेन काव्यदोषाः प्रदर्शिताः। तेन प्रोक्तं स्वग्रन्थे काव्यालङ्कारे सर्वथा पदमप्येकं न निगाद्यमवद्यवत् विलक्ष्मणा हि काव्येन दुःसुतेनैव निन्द्यते। न कवित्वम् अधर्माय व्याधये दण्डनाय वा कुकवित्वं पुनः साक्षान् मृत्तिमाहुर्मनीषिणः। काव्यं विरचयिता कविना अवधेयं यत् काव्ये शब्दस्यैकस्यापि प्रयोगः सदोषो न भवेत्। दोषयुतं काव्यं कुत्सितपुत्रैव निन्दनीयं भवति। यदि कश्चित् कविः नास्ति अकविरेव वर्तते तदा नास्ति हानिः। असौ अधर्मस्य पापस्य रोगस्य दण्डस्य वा पात्रं न संभवति। परं कुकवित्वं तु साक्षात् मृत्युतुल्यं मे भवति इति मनीषिणः प्राहुः। भामहेन काव्यालङ्कारे सविस्तरं काव्यदोषाः विवेचिताः। प्राचीनेषु आलङ्कारिकेषु भामहाचार्यकृतसदोषनिरूपणं विशिष्टम् अस्ति। तेन काव्यालङ्कारग्रन्थस्य प्रायशः सार्धभागे इत्युक्ते 70+ कारिकासु 25 काव्यदोषाः निरूपिताः। यथा तत्र सर्वप्रथमं सामान्यदोषाः निरूपिताः। ते सामान्यदोषाः सन्ति नेयार्थं क्लिष्टं मन्यार्थम् अवाचकम् अयुक्तिमत् गूढशब्दाभिधानं च कवयो न प्रयुञ्जते। भामहेन दोषविवेचनं 4 स्थलेषु कृतं। तत्र काव्यालङ्कारस्य प्रथम परिच्छेदस्य 37 कारिकायां 6 दोषाः, 47 कारिकायां 4 दोषाः, द्वितीय परिच्छेदे पुनः उपमायाः 7 दोषाः, चतुर्थे परिच्छेदे च 18 दोषाः निरूपिताः। येषां निरूपणं पंचम परिच्छेदपर्यन्तं गच्छति। तत्र नेयार्थदोषः, क्लिष्टदोषो, अन्यार्थदोषो, अवाचकदोषो, अयुक्तिमद्दोषो, गूढशब्दाभिधानदोषश्च। द्वितीयां श्रेण्याम् आगच्छति वाण्याः दोषः। तत्र श्रुतिदुष्टो अर्थदुष्टदोषः, कल्पनादुष्टदोषः, श्रुतिकाष्ठदोषश्चेति वाण्याः 4 दोषाः कथिताः भामहेन। यथा श्रुतिदुष्टार्थदुष्टे च कल्पनादुष्टम् इत्यपि श्रुतिकष्टं तथैवाहुर्वाचां दोषं 4 उपमायाः दोषः। भामहेन आचार्य मेधाविनमनुसृत्य 7 उपमादोषाः समुद्धृताः काव्यालङ्कारे। यथा हीनता असंभवो लिंगवचो भेदो विपर्ययः उपमानाधिकत्वं च तेन असदृशतापि च। ततः ते एते उपमादोषाः 7 मेधाविनोदिताः सोदाहरणलक्ष्यमाणो वर्ण्यन्ते अत्र च ते पृथक्। अन्यदोषाः काव्यालङ्कारस्य 4-5 परिच्छेदयोः भामहेन अन्येऽपि काव्यदोषाः निरूपिताः सन्ति। यथा अपार्थं व्यर्थमेकार्थं ससंशयमपक्रमं शब्दहीनं यतिभ्रष्टं भिन्नवृत्तं विसन्धि च देशकालकलालोक न्यायागम विरोधि च प्रतिज्ञा हेतुदृष्टान्तहीनं दुष्टं च निस्यते। अर्थात एते दोषाः काव्येषु न भवेयुः। तत्र भामहेन उपर्युक्तानां दोषाणां लक्षणम् उदाहरणं चापि काव्यालङ्कारे प्रतिपादितम् अस्ति। इदानीं दण्डीमते काव्यदोषः। दण्डिनापि काव्यनिर्माणे दोषपरिहारो नितराम् अनिवार्यो अभिमतः। तेन प्रोक्तं काव्यस्य सुसूक्ष्मोऽपि दोषो अक्षम्य एवावगन्तव्यः। स तु दोषः कान्ते वपुषि कुष्ठरोगः श्वित्रं इव प्रतीयते, जुगुप्साञ्च जनयति। निर्दुष्टा वाणी कविभ्यो गौरवाय कल्पते, परं सदोषा वाणी कवीनाम् अज्ञत्वं प्रकटयति। यथा गौरगौः कामरुधा सम्यक् प्रयुक्ता स्मर्यते बुधेः, दुष्प्रयुक्ता पुनः गोत्वं प्रयुक्तुः सैव शंसति। तदल्पमपि नोपेक्ष्यं काव्ये दुष्टं कथञ्चन स्याद् वपुः सुन्दरम् अपि श्वित्रेणैकेण दुर्भगम्। दण्डिना स्वग्रन्थे काव्यादर्शे 10 दोषाः भरतानुसारमेव प्रोक्ताः। यथा
अपार्थम व्यर्थमेकार्थम ससंक्षेमपक्रमं शब्दहीनं यतिभ्रष्टं भिन्नवृत्तं विसन्धिकं देशकालकलालोक न्यायागम विरोधि वा इति दोषादशैवेते वर्ज्या काव्येषु सूरिभिः। तत्र तेषां दोषाणां लक्षणम् उदाहरणं चापि निरूपितमस्ति। वामनमते दोषस्वरूपम् प्राचीनैराचार्यैः दोषाणां वर्णनं सामान्यरूपेण कृतं न तु वैशिष्ट्येन, न च ते दोषान् महत्त्वपूर्णविषयरूपेण प्रतिपादितवन्तः। प्राचीनाचार्याणां दोषवर्गीकरणमपि न तथा पूर्णतामुपेति। उत्तरवर्तिभिराचार्यैः दोषाणां वर्गीकरणं पदपदांशवाक्यार्थ रसादिकमपेक्षीकृतं। दोषविवेचने दोषाणां च वर्गीकरणे प्रथमः प्रयासो वामनस्यैव वर्तते। अस्मिन् वर्गीकरणे दोषाः चतुर्विधाः सन्ति: पदगाः, पदार्थगाः, वाक्यगाः, वाक्यार्थगाश्च। वामनेन अलङ्कारदोषाः अपि व्याख्याताः। तत्र वामनेन आहत्य 20 दोषाः निरूपिताः सन्ति। तत्र दोषसामान्यस्य लक्षणम् इत्थं कृतं तेन गुणविपर्ययात्मनो दोषाः इति गुणसामान्यस्य लक्षणं। वृत्तो तेनोक्तं काव्यशरीरे स्थापिते काव्यसौन्दर्याक्षेपहेतवः त्यागाय दोषा विज्ञातव्या इति। गुणानां ते विपर्ययाः तदात्मनो दोषाः। तत्र च उच्यते टीकाकारेण सौन्दर्यस्य गुणालङ्कारघटित चारुत्वस्याक्षेपः स्वस्थानात् प्रत्यापनं तस्य हेतवः तथाविधा दोषाः कविना ज्ञातव्या इत्यनेन दोषज्ञानस्य अवश्यकर्तव्यता उक्ता। तेषाम् अज्ञाने परित्यागात् मनः फलस्य दुर्लभत्वादिति भावः। दृश्यन्ते अस्मिन् दोषा इति दोषदर्शनं। दोषसामान्यलक्षणं वक्तुं सूत्रम् अवतारयति। विपर्यन्ते इति विपर्ययाः विपरीताः। कर्मार्थे अच प्रत्ययः। त एवात्मनो येषां ते विपर्ययात्मनो विपरीतस्वरूपा न तु अभावरूपाः इत्यर्थः। अनेन गुणविपरीतस्वरूपत्वं दोषसामान्यलक्षणम् उक्तं भवति। वामनमते दोषविभागः। वामनेन पदपदार्थवाक्यवाक्यार्थगताः चतुर्विधाः दोषाः प्रतिपादिताः। तत्र पददोषान् दर्शयितुम् आह दुष्टं पदम् असाधु, कष्टं ग्राम्यम्, अप्रतीतम् अनर्थकं च। अत्रोच्यते टीकाकारेण शब्दार्थशरीरं हि काव्यम्। अत्र शब्दः पदवाक्यात्मकः, अर्थश्च पदार्थवाक्यार्थरूपः। तत्र पदपदार्थप्रतिपत्तिपूर्विका वाक्यवाक्यार्थप्रतिपत्तिरिति क्रमम् अभिसन्धाय प्रथमं पददोषान् प्रतिपादयितुमाह पददोषान् इति। दुष्टं पदमिति प्रत्येकं सम्बन्धनीयम्। तत्र पञ्चपददोषाः वामनेन उक्ता, यथा असाधुपदं, कष्टं पदं, ग्राम्यं पदं, अप्रतीतं पदं, अनर्थकं पदं च। तत्र पञ्चविधानां पददोषाणां लक्षणम् अपि वामनाचार्येण तत्र प्रदत्तमस्ति। यथा शब्दस्मृति विरुद्धम असाधु, अर्थात शब्दस्मृत्या व्याकरणेन विरुद्धं पदम असाधु पदम भवति। शब्दशास्त्र मर्यादाम् उल्लङ्घ्य प्रयुक्तं शब्दस्मृति विरुद्धं। श्रुति विरसं कष्टं कर्णोदवेकरम् इत्यर्थः। विशिष्ट संदर्भ गर्भगतम् अपि सहृदय हृदयोद्वेगम् आविर्भावयति इत्यर्थः। लोकमात्र प्रयुक्तं ग्राम्यं। लोके एव यत् प्रयुक्तं पदं न शास्त्रे तद ग्राम्यं। ग्रामे हवं ग्राम्यमिति व्युत्पत्तिः। लोकमात्र सिद्धम् इत्यर्थः। तस्य काव्ये प्राचुर्येण प्रयोग अदर्शनात्। शास्त्रमात्र प्रयुक्तम् अप्रतीतं। शास्त्रे एव प्रयुक्तं यन्न लोके तद अप्रतीतं पदं, यथा नान्तरीयकं रूपस्कन्धस्य। पूर्णार्थम् अनर्थकं। पूर्णमात्र प्रयोजनम् अव्ययपदम् अनर्थकम्। इदानीं पदार्थगतदोषाः। वामनेन पंचपदार्थदोषाः निरूपिताः। यथा अन्यार्थनेय गूढ़ार्थाश्लील क्लिष्टानि च। अर्थात अन्यार्थ नेयार्थ गूढ़ार्थ अश्लील क्लिष्ट दोषाश्च पदार्थगत दोषाः सन्ति। वाक्यगत दोषाः। पदपदार्थ दोषान् प्रतिपाद्य वाक्य दोषान् दर्शयति। भिन्नवृत्तयति भ्रष्ट विसन्धीनि वाक्यानि, अर्थात भिन्नवृत्तयति भ्रष्ट विसन्धि वाक्य दोषाः भवन्ति। वाक्यार्थगत दोषाः एवं वाक्य दोषान् अभिधाय वाक्यार्थ दोषान् प्रतिपादयति। व्यर्थैकार्थ संदिग्धा अप्रयुक्तापक्रम अलोक विद्या विरुद्धानि च, अर्थात व्यर्थदोषः, एकार्थदोषः, संदिग्धदोषो, अप्रयुक्तदोषो, अपक्रमदोषो, लोकविरुद्धदोषो, विद्याविरुद्धदोषश्चेति सप्त वाक्यार्थदोषाः भवन्ति। इत्थम् आहत्य
विंशतिदोषाः प्रतिपादिताः वामनाचार्येण। रुद्रटाचार्यमते दोषविभागः। वामनानन्तरं रुद्रटेन स्वग्रन्थे काव्यालङ्कारे 26 दोषाः निरूपिताः। तत्र 7 पददोषाः निरूपिताः सन्ति। रुद्रटात् अनन्तरं ध्वनिवादीनां कालः। इदानीं ध्वनिवादीनाम् आचार्याणां मते दोषस्वरूपम्। आनन्दवर्धनानन्तरं साहित्यशास्त्रे दोषानां स्वरूपं परिवर्तितम्। आनन्दवर्धनेन ध्वन्यालोके दोषानां सम्बन्धो रसेन सह स्थापितः। ध्वनिकारात् पूर्वं भरतभामह दण्डी उद्भट वामन रुद्रट प्रभृतिभिराचार्यैः दोषस्य सम्बन्धो गुणैः सह निर्धारितः। यद्यपि ध्वनिकारेण दोषतत्त्वस्य स्वरूपं न प्रतिपादितं, परं दोषसन्दर्भे तेनोक्तं श्रुतिदुष्टादयो दोषा अनित्याय च दर्शिताः ध्वन्यात्मन्येव शृङ्गारे ते हेया इत्युदाहृताः। अर्थात अनित्यादोषाश्च ये श्रुतिदुष्टादयः सूचिताः ते अपि न वाच्ये अर्थमात्रे न च व्यङ्ग्ये शृङ्गारव्यतिरेकिणि शृङ्गारे वा ध्वनैरतनात्मभूते किन्तर्हि ध्वन्यात्मन्येव शृङ्गारे अंगितया व्यङ्ग्ये ते हेया इत्युदाहृताः। अन्यथा हि तेषाम् अनित्यदोषतेव न स्यात्। रसदोषानां प्रथमं निरूपणम् आनन्दवर्धनेन ध्वन्यालोके विहितं। तदनन्तरम् अन्यध्वनिवादिनः आचार्याः अपि तस्यैव रसदोषस्य विस्तरेण निरूपणं कृतं। यथा च उक्तम् आनन्दवर्धनेन ध्वन्यालोके विरोधिरसम्बन्धि विभावादि परिग्रहः विस्तरेणान्वितस्यापि वस्तुनो अन्यस्य वर्णनम् अकाण्ड एव विच्छितिर अकाण्डे च प्रकाशनं परिपोषं गतस्यापि पौनः पुण्यनदीपनं रसस्य स्याद विरोधाय वृत्त्यनौचित्यमेव च। इत्थम् आनन्दवर्धनानन्तरं साहित्यशास्त्रे प्रमुखरूपेण रसदोषस्य विवेचनं प्रारब्धम्। ततः पूर्वं रसदोषाणां परिकल्पना न आसीत्, यतः काव्यशास्त्रस्य प्रारम्भिके युगे दोषाणां निरूपणं काव्यगुणान् आधृत्य एव जातम्। ध्वनिवादिनः आचार्याः आनन्दवर्धनमनुसृत्यैव दोषस्वरूपं प्रतिपादितवन्तः। तेषु आचार्येषु मम्मट विश्वनाथो प्रमुखो स्तः। एतौ द्वौ आचार्यौ स्पष्टरूपेण दोषस्वरूपं निरूपितवन्तौ, अथ च सविस्तरं दोषभेदान् अपि प्रतिपादितवन्तौ। तत्र कवप्रकाशस्य सप्तमे उल्लासे साहित्यदर्पणस्य चापि सप्तमे परिच्छेदे दोषसामान्यलक्षणं दोषाणां वर्गीकरणं दोषभेदाश्च निरूपिताः सन्ति। तत्र आदौ काव्यप्रकाशे निरूपितः काव्यदोषः पूर्वं प्रस्तूयते। मम्मट विश्वनाथयोर्मते दोषस्वरूपम्। आभरताद विश्वनाथसमयं यावद् बहुभिर्मनीषिभिराचार्यैर्दोषाः प्रदर्शिताः, तेषां स्वरूपाणि च व्याख्यातानि। परन्तु अत्र मम्मटाचार्यस्य कविराज विश्वनाथस्य च दोषविवेचनं पूर्णत्वम् उपेति। प्रायशः ताभ्यामेव दोषनिरूपणं व्यवस्थितं समग्रं च विद्यते। अनयोः काव्यशास्त्रकारयोः दोषविवेचने प्रायशः सर्वेषामेव आचार्याणां दोषवर्णनानि अन्तर्भावितानि भवन्ति। अत्र ध्वनिवादीषु मम्मट विश्वनाथयोः ग्रन्थयोः साहाय्येन काव्यदोषाः वर्ण्यन्ते। काव्ये दोषाः कथं सम्भवन्ति, काव्यदोषस्वरूपं कीदृशं भवति, विचारणीयोऽयं विषयः प्रथमः। मम्मटेन दोषस्वरूपम् एवं निरूपितं यथा मुख्यार्थहतिरदोषो रसश्च मुख्यः तदाश्रयादवाच्यः उभयोपयोगिनः स्युः शब्दाद्याः तेन तेष्वपि सः। तत्र वृत्तो तेनोक्तं हतिरे अपकर्षः शब्दाद्या इत्याद्यग्रहणाद् वर्णरचने। अत्र वाच्योपि मुख्यः अपि शब्दो अत्र लुप्तो ज्ञेयः। मुख्यार्थस्यापकर्षकानि तत्त्वानि दोषाः उच्यन्ते। काव्ये रसेव मुख्यो अर्थः, अतो रसस्यापकर्षकानि तत्त्वानि दोषाः सन्ति। यतो रसस्याभिव्यक्तिः शब्दार्थाश्रयेण संजायते, अतो दोषाः शब्दार्थगतापि भवन्ति। मम्मटाचार्यस्याभिप्रायो वर्तते न केवलं रसो मुख्यो अपितु वाच्योपि मुख्यः। अत्र च उक्तं टीकाकारेण माणिकचन्द्रेण एतेन रसापकर्ष हेतुत्वं दोषानां सामान्यलक्षणम् उक्तं। तदाश्रयाद् अर्थात् तस्य रसस्य आश्रयभूतत्वात् वाच्योपि अर्थो मुख्यः। अपि शब्दो अत्र
लुप्तः ज्ञेयः। उभयेति रसवाच्यो न केवलं रसवाच्ययोः किन्तु शब्दादिष्वपि स दोषः वाच्यः। शब्दादीनां रसे वाच्ये च उपयोगसद्भावात् तेष्वपि स दोषः स्यात् इत्यर्थः। दोषस्वरूप संदर्भे विश्वनाथस्याभिमतम्। साहित्यदर्पणस्य प्रथमे परिच्छेदे सप्तमे परिच्छेदे च विश्वनाथेन दोषस्वरूपम् एवं निरूपितम्। दोषाः कारणत्वादिवत् दोषाः तस्याः अपकर्षकाः। श्रुतिदुष्टापुष्टार्थत्वादयः कारणत्वखञ्जत्वादयैव शब्दार्थद्वारेण देहद्वारेणैव व्यभिचारी भावादयः स्वशब्द वाच्यत्वादयो मूर्खत्वादय इव साक्षात् काव्यस्यात्मभूतं रसम् अपकर्षयन्तः काव्यस्यापकर्षकाः इति उच्यन्ते। पुनः सप्तमे परिच्छेदे तेनोक्तं रसापकर्षकाः दोषाः ते पुनः पंचधा मताः पदे तदंशे वाक्ये अर्थे संभवन्ति रसे अपि यत्। अत्र जिज्ञासा उत्पद्यते यत्र गुणरीत्यलङ्कारतत्त्वानि यानि उत्कर्षहेतवः सन्ति तेषां पूर्वं निरूपणम् उचितम् आसीत् तर्हि कथं पूर्वं दोषनिरूपणं कृतम्। अत्र च उच्यते टीकाकारेण हेयहानिपूर्वकम् उपादेयोपादानमिति सूचयितुं दोषनिरूपणस्य प्राथमिकत्वं। तत्र रसापकर्षकाः दोषाः इत्यत्र रसपदेन विभावादयो अपि उच्यन्ते। तदपकर्षकस्यापि दोषत्वेन उदाहरिष्यमाणत्वात् दूषयति काव्यमिति दोषपदेन दुःस्रवत्वादिरुच्यते। भावसाधनेन तु काव्यापकर्ष एव। काव्यापकर्षश्च त्रिधा रसादिप्रतीतिप्रतिबन्धः रसादिप्रकर्षप्रतीतिप्रतिबन्धः रसादिप्रतीतिविलम्बनं च। तत्र दुष्टेषु क्वचित् रसस्य अप्रतीतिरेव क्वचित् प्रतीयमानस्यापकर्षः क्वचित्तु विलम्बः। इत्थं विश्वनाथमते अपि रसस्यापकर्षकानि तत्त्वानि दोषाः सन्ति। ते च दोषाः पदगताः पदांशगताः वाक्यगताः अर्थगताः रसगताश्च भवन्ति। अलङ्कारवादिना जयदेवेन दोषानां स्थितिः शब्दे अर्थे च सुविकृता। तेन दोषलक्षणमेवं विहितं दोषः स भवति यो मनः समुद्वेजयति। काव्यस्य रामणीयकं च हिनस्ति। दोषोऽयं शब्दे अर्थे चावतिष्ठते यथा स्याच्चेतो विशतायेन साक्षता रमणीयता शब्दे अर्थे न कृतोन्मेषं दोषम् उद्घोषयन्ति तम्। दोषस्वरूप निरूपण प्रसंगे तेषां नित्यत्वम् अनित्यत्वं चापि विचारणीयं। दोषाः द्विविधाः प्रकीर्त्यन्ते नित्यदोषाः अनित्यदोषाश्च। रसाभिव्यक्तिमपेक्ष्य विभाजनम् एतद् आचार्यैर्विहितं। केचन दोषाः सर्वासु अवस्थासु दोषाः भवन्ति ते नित्यदोषाः कथयन्ते यथा च्युतसंस्कृत्यादयो दोषाः सन्ति। परन्तु केचन दोषाः अनित्या अपि सन्ति। ते केषाञ्चिद् रसानाम् अभिव्यक्तिप्रसङ्गे दोषाः वर्तन्ते परम् अन्यरसानाम् अभिव्यक्तिकाले ते न दोषाः अपि तु गुणाः एव संलक्ष्यन्ते। यथा श्रुतिकटुत्वादयो दोषाः। श्रुतिकटुत्वं शृङ्गाररसप्रसङ्गे तु दोषः परं रुद्रादिरसप्रसङ्गे गुण एव। इदानीं दोषानां वर्गीकरणं लक्षणानि च। दोषं परिभाषमाणेन मम्मटाचार्येण त्रिविधाः दोषाः प्रकीर्तिताः। रसदोषाः पददोषाः अर्थदोषाश्च। तदनन्तरं पददोषाः अपि त्रिविधाः प्रोक्ताः। पददोषाः पदांशदोषाः वाक्यदोषाश्च। एवञ्च मम्मटोक्ताः दोषाः पंचसु वर्गेषु विभज्यन्ते। तत्र पददोषाः पदांशदोषाः वाक्यदोषाः अर्थदोषाः रसदोषाश्च। विश्वनाथः साक्षादेव दोषान् पंचसु वर्गेषु विभाजितवान्। पददोषाः पदांशदोषाः वाक्यदोषाः अर्थदोषाः रसदोषाश्च। अलङ्कारदोषाः पदगतदोषाः सन्ति इति प्रतिपादयद्भिरपि आचार्यैः तैः पृथग् वर्णिताः। इदानीम् एतेषु पंचसु वर्गेषु विभक्ताः ये दोषाः सन्ति तेषु सर्वप्रथमं पददोषाः आगच्छन्ति। अतएव सर्वप्रथमं पददोषानां निरूपणम् अत्र प्रस्तूयते। इदानीं पददोषाः मम्मटेन विश्वनाथेन च पददोषानां षोडश भेदाः प्रकाशिताः। तेषां च विवेचनम् अत्र क्रमशः प्रस्तूयते। तत्र मम्मट प्रतिपादिताः पददोषाः दुष्टं पदं श्रुतिकटु च्युत संस्कृत्य प्रयुक्तम् असमर्थं निहितार्थम् अनुचितार्थं निरर्थकम् अवाचकं त्रिधाश्लीलं
संदिग्धम अप्रतीतम ग्राम्यम नेयार्थम अथ भवेत् क्लिष्टम अभिमृष्ट विधेयांशम विरुद्धमतिकृत समासगतमेव। अत्र दुष्टम पदमिति विधेयं सर्वत्रान्वयि, अर्थात षोडश भेदेषु पदम दुष्टम भवति, अतएव पददोषाः कथ्यन्ते। पदशब्देन अत्र सुबन्तं तिङन्तं तत्प्रकृतिभूतं प्रातिपदिकादि च गृह्यते। विभक्ति प्रत्ययादेस्तु पदैकदेशत्वम् अग्रे वक्ष्यति। तत्र श्रुतिकटु श्रुत्युद्वेगजनकं परुषवर्णनं च्युत संस्कृति व्याकरणलक्षणहीनम् असाधुपदमिति अप्रयुक्तं यथा आमनातमपि कविभिर्नादृतम् असमर्थं तदर्थावबोधकं निहतार्थं अर्थान्तरपतित्या प्रकृतव्यवधायकम् अनुचितार्थम अयोग्यार्थकम निरर्थकम पादपूर्णमात्रार्थकम अवाचकम अनभिधायकम अश्लीलम ब्रीडा निंदा शुभ विधया त्रिधा त्रिप्रकारकम ब्रीडा निंदा अशुभ विधया त्रिधा त्रिप्रकारकम संदिग्धम नानार्थे संदेह विषयभूतम अप्रतीतम यत किंचित शास्त्र परिभाषितम ग्राम्यम ग्रामे भवो ग्राम्ये लोकः तन्मात्र प्रयुक्तम नेयार्थम निषिद्धम अपि लक्षणया प्रयुक्तम इदम दोषजातम केवल पदगतम समासगतम च अथ क्लिष्टादि समासगतमेव इति अन्वयः क्लिष्टम बलाद व्याख्ययार्थकम अभिमृष्ट विधेयांशम अभिमृष्टः प्राधान्येनानुक्तः गुणीभूतः विधेयांशो यत्र तादृशं विरुद्धमतिकृत विरुद्धस्य मतिं विरुद्धां विपरीतां वा मतिं करोति इति। एते षोडश पददोषा इति भावः। तत्र श्रुतिकटु यथा। इदानीं श्रुतिकटु पददोषः कठोरवर्णविन्यासात् कर्णयोः कटुत्वेन प्रतीयमाने पदे श्रुतिकटुदोषः सम्पद्यते। इदं मधुररसे एव दूषकं प्रतिकूलवर्णं तु सर्वत्र रसे। अतएव परुषवर्णरूपं दुष्टम् उक्तं यतः परुषवर्णत्वं रुद्रादिषु अदुष्टत्वं वस्तुतः रसाद्यपकर्षकं श्रोतुः उद्वेगजनकत्वं श्रुतिकटुलक्षणमिति बोध्यम्। अयं पददोषो माधुर्यवत् शान्तकरुणशृङ्गारसप्रधानकाव्ये एव यच्च श्रुतिवैरस्याधायकशब्दत्वं श्रुतिकटुत्वमिति कैश्चिद् उक्तं तन्न। च्युत संस्कृति दोषः द्वितीयो पददोषः भवति च्युत संस्कृतिः। व्याकरण नियमहीने प्रयुज्यमाने पदे च्युत संस्कृति दोषो भवति। च्युता स्खलिता संस्कृतिः संस्करणं व्याकरणलक्षणानुगमो यत्र तद इति। यद भाषा संस्कार व्याकरणलक्षण विरुद्धं तद भाषायां च्युत संस्कृति इति भावः। अतएवोक्तं व्याकरणलक्षणहीनमिति अप्रयुक्तं तथा आमनातम् अपि कविभिर्नादृतं। व्याकरणादिनियम शुद्धम् अपि पदं यदा कविः अप्रचलितार्थं बोधयितुं प्रयुनक्ति तदा अप्रयुक्त दोषो निगद्यते। कोश व्याकरणादि शास्त्र सिद्धम् अपि कविभिः न प्रयुक्तम् इति कवि संप्रदाय निषिद्ध प्रयोगवत्। उदाहरणं यथा अयं दारुणाचारः सर्वदैव विभाव्यते तथा मन्ये देवतो अस्य पिशाचो रक्षसो अथवा। अत्र दैवत शब्दो देवतानि पुंसि वा इति पुंस्यामनातो अपि न किंचित् प्रयुज्यते। अत्र पुल्लिंगो देवत शब्दो अमरकोशे प्रथमकाण्डे प्रथमवर्गे आमनातोऽपि कविभिर्न क्वापि प्रयुक्तः इति अप्रयुक्तत्वं दोषः। असमर्थं चतुर्थं पददोषं प्रदर्शयति। यत् तदर्थं पठ्यते न च तत्रास्य शक्तिः। अर्थात अभिष्टार्थवाचकम् अपि पदं यदि प्रसंगविशेषे स्वाभिष्टम् अर्थं प्रतिपादयितुम् असमर्थं भवति तदा तत्पदम् असमर्थदोषयुतं भवति। तेन यत् तदर्थं परिपठितम् अपि प्रकृतस्थले विवक्षितार्थसामर्थ्यरहितम् इत्यर्थः। यथा हन्ति इति पदं गमनार्थे असमर्थो अस्ति। धातुपाठे हन हिंसागत्यो इति गमनार्थे परिपठितो अपि हन्ति तत्प्रत्ययायने स्वरूपायोग्यः। निहतार्थं कश्चित् पदस्य द्वौ अर्थो भवतः। एको अर्थस्तु प्रसिद्धो अपरस्यार्थो अप्रसिद्धः। यदि तत्पदम् अप्रसिद्धे अर्थे प्रयुज्यते तदा तत्र निहितार्थदोषो विद्यते। निहितः प्रसिद्धेन अविवक्षितेन अर्थेन अप्रसिद्धतया व्यवहितो विवक्षितः अर्थो यस्य तदित्यर्थः। अनुचितार्थं पददोषः।
यदि कस्मादपि पदाद् अनुचितार्थस्य प्रतीतिर्भवति तदा तत्पदम् अनुचितार्थदोषयुक्तं जायते। अनुचितो विवक्षितार्थ तिरस्कारक धर्म व्यंजको अर्थो यस्य तद इत्यर्थः। उदाहरणं तपस्विभिर्या शुचिरेण लभ्यते प्रयत्नतः क्षत्रिभिरिष्यते च या प्रयान्ति तामाशु गतिं यशस्विनो रणाश्वमेघे पशुतामुपागतः। अत्र पशुताम् इत्यनुचितार्थं कातरत्वाभिव्यक्तया वर्णनीयस्य शौर्यस्य तिरस्कारात्। निरर्थकं केवलं पादपूर्तये प्रयुक्तं कमप्यर्थ विशेषम अप्रतिपादयत् पदम निरर्थक दोषयुतं वर्तते। यथा चोक्तं मम्मटेन निरर्थकं पादपूर्ण मात्र प्रयोजनं चादिपूरं वृत्त न्यूनता परिहार मात्र प्रयोजनकमिति यावत् च ह वै खलु पादपूरणे इति। अवाचकम् अष्टमं पद्दोषं वर्णयति। यदि पदं कञ्चित् तथाविधम् अर्थं बोधयितुं प्रयुज्यते यत् कोशग्रन्थेषु तदर्थबोधकं न विद्यते तदा तत्पदम् अवाचकदोषयुतं विगद्यते। उदाहरणं यथा अवन्द्यकोपश्च विहन्तुरापदां भवन्ति वश्याः स्वयमेव देहिनः अमर्षशून्येन जनसजन्तुना न जातहार्दन न विद्विषादरः। अत्र जन्तुपदं विवक्षितेन अदातृत्वेन रूपेण अवाचकम्। अश्लीलम् अश्लीलत्वदोषः त्रिधा भवति। व्रीडाव्यञ्जकः जुगुप्साव्यञ्जकः अमङ्गलव्यञ्जकः। अनुचित व्रीडाभिव्यञ्जने अनुचित जुगुप्साबोधने अनुचितामङ्गलप्रतीतौ च अश्लीलत्वदोषः संजायते। व्रीडानां लज्जा जुगुप्सानां घृणा अमङ्गलनां मङ्गलविरोधी। यदि काव्येषु व्रीडा जुगुप्सा अमङ्गलवाचक शब्दाः कविभिः प्रयुज्यन्ते तदा अश्लीलपददोषं भवति। संदिग्धं यदि कश्चित् पदस्य द्वयोरर्थयोः संगतिर्भवति सन्देहः तत्र वर्तते कस्मिन् अर्थे पदस्य प्रयोगः कृतो अस्ति तदा संदिग्धदोषो भवति। अप्रतीतं यत् केवलं शास्त्रे प्रसिद्धं केवलं शास्त्रेषु प्रयुक्ते पारिभाषिकपदे प्रयुज्यमाने अप्रतीतदोषो निगद्यते। उदाहरणं यथा सम्यग्ज्ञानमहाज्योतिर्दलिताश्रयताजुषः विधीयमानम् अप्येतन्न भवेत् कर्मबन्धनम्। अत्र आशयशब्दो वासनार्थः। वासना चात्र संसारनिदानं मिथ्याज्ञानजन्यः संस्कारविशेषः। स च एवं भूतः आशयशब्दः क्लेशकर्म विपाकाशयैरपरामृष्टः पुरुषविशेषः ईश्वरः इति पातञ्जलयोगसूत्रात् योगशास्त्रे एव प्रसिद्धो नान्यत्रेति बोध्यं। ग्राम्यं ग्राम्यजनैरेव प्रयुक्तं शिष्टजनैः अप्रयुज्यमानस्य पदस्य प्रयोगे सति ग्राम्यदोषो संजायते। यथा चोक्तं मम्मटेन यत् केवलं लोके स्थितं तत् ग्राम्यं। द्वादशं पददोषं ग्राम्यं व्याचष्टे। ग्रामे भवो ग्राम्यो अविदग्धो न तु सभ्यः तत् प्रयुक्तं ग्राम्यमिति। आपामरं सर्वलोकप्रसिद्धं ग्राम्यम् अप्रयुक्तं तु शास्त्रसिद्धत्वात् न तथेति भेदः इति टीकाकारः। उदाहरणं यथा गल्लभल्लादयः शब्दाः। नेयार्थं तथाविधस्य पदस्य प्रयोगे यत्र बलात् लक्षणया अभीष्टार्थसंगतिः क्रियते परं न तत्र रूढ़ा लक्षणा नापि च प्रयोजनवती लक्षणा संगता भवति तत्र नेयार्थदोषो भवति। नेयो न्यायपरिहारेण कवेः स्वेच्छया कल्पनीयो अर्थो यस्य तद् इत्यर्थः। रूढ़िं प्रयोजनं वा विना शक्यसम्बन्धमात्रेण अशक्यार्थोपस्थापनमिति यावत्। तथा च नेयत्वमनां रूढ़िप्रयोजनाभ्यां विना निषिद्धाया लक्षणा तद्विश्वत्वम्। उदाहरणं यथा शरतकालसमुल्लास पूर्णिमा शरवरी प्रियं करोति ते मुखं तन्वी चपेटापातनातिथिम्। अत्र चपेटापातनेन निर्जितत्वं लक्ष्यते। तत् अत्र चपेटापातनातिथिपदं मुख्यार्थबाधात् निर्जितत्वे लक्षणया प्रयुक्तं। क्लिष्टं प्रयुज्यमानात् पदाद् अभीष्टस्यार्थस्य प्रतीतो क्लिष्टायां सत्यां क्लिष्टदोषो निगद्यते। क्लिष्टादिकं दुष्टं पदं समासगतमेव इत्यभिसम्बन्धः। अयं भावः क्लिष्टत्वादिदोषत्रयं पदान्तसाहित्येनैव सम्भवति। क्लिष्टं यतः अर्थप्रतिपत्तिर्व्यवहिता अर्थप्रतीतो क्लेशपद इत्यर्थः। आकांक्षा सति तात्पर्यज्ञानरूपकारणविलम्बेन विलम्बात् स्वार्थबोधजनकमिति यावत्। अर्थस्य विवक्षितस्यान्वितविशेषस्यार्थस्य प्रतिपत्तिः प्रतिपत्तिर्व्यवहिता विलम्बिता इति। इदानीम् अविमृष्टविधेयांशदोषः। यत्र वाक्यस्य विधेयांशः प्राधान्यं न निर्दिश्यते अप्रधानत्वेन चावतिष्ठते तत्र अविमृष्टविधेयांशो दोषो भवति।
विधेयांशो विधेयरूपो अंशो वाक्यार्थस्य भागः साध्यांशः प्राधान्यं चात्र विधेयता प्रतीति योग्यत्वम् अभिमृष्टः प्राधान्यन अनिर्दिष्टो विधेयांशो यत्र तत् उदाहरणं यथा वपुरविरूपाक्षमलक्षजनमता दिगंबरत्वेन निवेदितं वसु वरेषु यद्बालमृगाक्ष मृग्यते तदस्ति किं व्यस्तम् अपि त्रिलोचने। अत्र वरेषु मार्गणीयानां धर्माणां वैकल्य दर्शन प्रस्तावाजन्यम् अलक्ष्यत्वं विधिस्थितं तच्च समासे न्यगभूतम् इति अविमृष्ट विधेयांशत्वं दोषः विरुद्धमतिकृत पददोषः। यस्मिन् पदप्रयोगे विवक्षितार्थ विरुद्धार्थ प्रतीतिर्भवति तत् पदं विरुद्धमतिकृत दोषितम् अस्ति। यथा च उदाहरणं सुधाकर कराकार विशारद विचेष्टितः अकार्यमित्रमेको वशो तस्य किं वर्णयामहे। अत्र कार्यं विना मित्रमिति विवक्षितम् अकार्ये मित्रमिति तु प्रतीतिः। इदानीं पदांशदोषाः उपरयुक्तेषु षोडशदोषेषु केचन पदांशदोषाः भवन्ति। यथा चोक्तं मम्मटेन अपाशच्युत संस्कारमसमर्थं निरर्थकं वाक्ये अपि दोषाः सन्ति एते पदस्यांशे अपि केचन। तत्र मम्मटेन सप्त पदांश दोषा वर्णिताः यथा श्रुतिकटु निहतार्थ निरर्थक अवाचकाश्लील संदिग्धेन संदिग्ध नेयार्थाश्च पदांश दोषाः अपि सन्ति। पदांश दोषानाम् एतेषां स्वरूपादिकं पददोष तुल्यमेव अवगन्तव्यम्। इदानीं विषय संग्रहः। इत्थं पाठे अस्मिन् साहित्यशास्त्रे ये दोषाः निरूपिताः सन्ति तेषां काव्यदोषानाम् अत्र प्रतिपादनं मया कृतं। तत्र सर्वप्रथमं साहित्यशास्त्रे दोषस्वरूपं किम्। साहित्यशास्त्राचार्याणां यत् दोषविषयकं चिन्तनम् अस्ति तत् चिन्तनम् ऐतिहासिककालक्रमेण अत्र मया प्रस्तुतं। तत्र भरतादारभ्य कविराज विश्वनाथ पर्यन्तं ये साहित्यशास्त्राचार्याः सन्ति तेषां सर्वेषां साहित्यशास्त्रकाराणां दोषविषयकं मतम् अत्र क्रमशः प्रस्तुतं। तेनैव सह केन आचार्येण कति दोषाः निरूपिताः तदपि अत्र मया प्रतिपादितं। पुनः दोषानां यत् वर्गीकरणं साहित्यशास्त्रे उपलभ्यते तद् वर्गीकरणमपि अत्र आचार्यानुसारं मया प्रतिपादितं। तत्र सर्वप्रथमं वामनाचार्य प्रतिपादितं दोषवर्गीकरणं निरूप्य तदनन्तरं मम्मट विश्वनाथयोः किं मतम् अस्ति दोषस्वरूपसन्दर्भे तदपि अत्र मया प्रतिपादितं। मम्मट विश्वनाथाभ्यां प्रायशः पंचविधाः दोषाः निरूपिताः सन्ति। तत्र पददोषाः पदांशदोषाः वाक्यदोषाः अर्थदोषाः रसदोषाश्चेति। एते पंचविधाः दोषाः सामान्यरूपेण अत्र वर्णिताः। एतेषु पंचविधेषु दोषेषु ये पददोषाः सन्ति तेषां पददोषानाम् अत्र लक्षणमपि प्रतिपादितम् उदाहरणं चापि प्रदर्शितं। तत्र पददोषेषु षोडशविधाः सामान्याः पददोषाः सन्ति। तेषां षोडशविधानां पददोषानां लक्षणम् उदाहरणं च काव्यप्रकाशग्रन्थमनुसृत्य साहित्यदर्पणग्रन्थमनुसृत्य अत्र मया प्रतिपादितम्। अनेन विवेचनेन साहित्यशास्त्रे दोषतत्त्वस्य किं स्वरूपं तत्र दोषस्वरूपसन्दर्भे कालक्रमेण कथं परिवर्तनं जातम् अथ च ये पददोषाः सन्ति तेषां षोडशविधानां पददोषानां पदांशदोषानां च किं च लक्षणं विद्यते तस्य किम् उदाहरणम् अस्ति तदपि मया अत्र प्रतिपादितं। धन्यवादः।